कवचम्। श्रीसूर्यध्यानं रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सूरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधृणिः पातु। वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानम्। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानम्। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम्। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके। दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं। भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु। माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रं। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं। ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके। दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं। भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु। माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रं। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यध्यानं। रक्ताम्बुजासनं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि। पद्मद्वयाभयवरान् दधतं कराब्जहु। माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रं। श्रीसूर्यप्रणामः। जपाकुसुम सङ्काशं काश्यपेयं महाधुतिं ध्वान्तारिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपे सम्यक्। योधिते स्वस्थमानसः। स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्री माध्याज्ञवल्क्य मुनिविरचितं सूर्यकवचस्तोत्रं सम्पूर्णम्।